अथ द्वितीयः श्रीरामाष्टकम्। कृतार्थदेववन्दनम् दिनेशवंशनन्दनम् सुशोभिपालचन्दनम् नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकम् शिलाविपत्तिहारकम् महाधनुर्विदारकम् नमामि राममीश्वरम्। स्वतातवाक्यकारिणम् तपोवने विहारिणम् करेषु चापधारिणम् नमामि राममीश्वरम्। कुरङ्गमुक्तसायकम् जटायुमोक्षदायकम् प्रवित्तकीशनायकम् नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिम् निबद्धनिम् नगापतिम् दशास्य वंशसङ्क्षतिम् नमामि राममीश्वरम्। विदीनदेवहर्षणम् कपीप्सितार्थवर्षणम् स्वबन्धुशोककर्षणम् नमामि राममीश्वरम्। गतारिराज्यरक्षणम् प्रजाजनार्तिभक्षणम् कृतास्तमोहलक्षणम् नमामि राममीश्वरम्। ऋताखिलाचलापरम् स्वधामनीतनागरम् जगत्तमोदिवाकरम् नमामि राममीश्वरम्। इदम् समाहितात्मना नरो रघुत्तमाष्टकम् पठन्निरन्तरम् भयम् भवोद्भवम् न विन्दते। पठन्निरन्तरम् भयम् भवोद्भवम् न विन्दते।